मार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायक एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्याया पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरप्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः. सुरू करा वर्षाताई, नंतर शैलाताई, नंतर कोण घेणारे त्या दाणेकर आणि नंतर मग मी लास्टला. बाकीच्यांनी म्यूट ठेवून आपलं समोर पुस्तक ठेवून आपल्या सोबत म्हणायचं आहे सगळ्यांनी. वक्रतुंड महाकाय सूर्यकोटी समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा. ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्चिमाक्षभिर्यजत्रः स्थिरे अंगे तृष्टुवासाः तनुभिः वेशेम देवहितं यदायुः. ओम स्वस्ति न इंद्रो वृद्धश्रवः स्वस्ति न पूषा विश्ववेदः स्वस्ति नस्त्राक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु. ओम शांति शांति शांति. ओम नमस्ते गणपतये. त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात अवपुरस्तात् अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात. त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं तत्त्वो जायते सर्वं जगदं तत्त्वं तिष्ठति सर्वं जगदं त्वयलयमेष्यति सर्वं जगदं त्वयि त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवःस्वरं गणादिं त्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः कर्तारः अर्धेन्दुरसीतं तारेणं रुद्धमेतत्त्वमनुस्वरूपं. गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तिरूपं बिन्दुरुत्तररूपं नादः सन्धानं सहिता सन्धिः. सैषा गणेश विद्या गणकऋषिः निचरुद्गायत्री छन्दः गणपतिर्देवता. ओं गं गणपतये नमः. ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रदं च वर्धं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शुल्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः. नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः. एतत् अथर्वशीर्षयोदिते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेदते स सर्वविघ्नेन बाध्यते स पञ्चमहापापात् प्रमुच्यते. सायं धियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति. सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधियानो अपविघ्नो भवति. धर्मार्थ काम मोक्षं च विन्दति इदम् अथर्वशीर्षम शिष्याय न देयम् यो यदि मोहाद्यासति स पापीयान् भवति. सहस्रावर्तनात् यं यं काममधीते तं तं अनेन साधयेत अनेन गणपतिं विषिञ्चति. स वाग्मी भवति चतुर्थ्या मनुष्यं जपति स विद्यावान् भवति इत्यर्थवर्णवाक्यं ब्रह्माद्या वर्णं विद्यात् न बिभेति कदाचनेति. यो दुर्वाङ्कुर्यजति स वैश्रवणोपमो भवति यो लाजर्यजति स यशवान् भवति स मेधावान् भवति यो मोदक सहस्त्रेण यजति स वांछित फलं वाप्नोति. यः साज्य सम्मिर्भिर्यजति स सर्व लभते स सर्व लभते. अष्टो ब्राह्मणान् सम्यक् ग्रहीत्वा सूर्यवर्चस्वी भवति. सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वा जपत्वा सिद्धमन्त्रो भवति. महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति. यः एवं वेद इत्युपनिषत्. ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्चिमाक्षभिर्यजत्रः स्थिरे अंगे तृष्टुवासाः तनुभिः वेशेम देवहितं यदायुः. ओम स्वस्ति न इंद्रो वृद्धश्रवः स्वस्ति न पूषा विश्ववेदः
स्वस्ति नस्त्राक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं भूतं वच्मि सत्यं वच्मि। अवत्वमामं वक्तारमं श्रोतारमं दातारमं धातारमं अनुचारमं शिष्यमं पश्चात्तातमं पुरस्तात्तावोत्तरात्तात् दक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदं तत्त्वस्तिष्ठति सर्वं जगदं त्वय्यमेष्यति सर्वं जगदं त्वयि प्रत्ययति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरं गणादिं पुरमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः पर्तारः अर्धेन्दुलसितं तारेणं रुद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपमाकारो मध्यमरूपम् अनुस्वारशान्त्यरूपं बिन्दुर उत्तररूपं नादः सन्दानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषिः निचरुद्गायत्री छन्दः गणपतिर्देवता। ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रदं च वर्दं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायत्यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि। अवत्वमामं वक्तारमं श्रोतारमं दातारमं धातारमं अनुचारमं शिष्यमं पश्चात्तात् पुरस्तात् उत्तरात्तात् दक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वस्तिष्ठति सर्वं जगदं त्वय्यमेष्यति सर्वं जगदं त्वयि प्रत्ययति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरं गणादिं पुरमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः पर्तारः अर्धेन्दुलसितं तारेणं रुद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपमकारो मध्यमरूपमनुस्वारः शान्तिरूपं बिन्दुर उत्तररूपं नार्धः सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषिः निचरुद्गायत्री छन्दः गणपतिर्देवता। ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रदं च वर्दं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायत्यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि। अवत्वमामव वक्तारमव श्रोतारमव दातारमव धातारमव अनुचारमव शिष्यमव पश्चात्तातव पुरस्तातव उत्तरात्तातव दक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते सर्वं जगदं तत्त्वस्तिष्ठति सर्वं जगदं त्वय्यमेष्यति सर्वं जगदं त्वयि प्रत्ययति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं
त्वं ब्रह्मस्त्वं विष्णुस्त्वं रुद्रस्त्वं इंद्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चंद्रमास्त्वं ब्रह्म भूर्भुवस्वरं गणादिं पुरमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः पर्तारः अर्धेन्दुरसितं तारेण वृद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपमाकारो मध्यमरूपम् अनुस्वारः शान्तरूपं बिन्दुरुत्तररूपं नादः स्कन्दानं सहितासन्धिः तैषा गणेश विद्या गणकुरुषिः निचरुद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशवं कुशधारिणं रदं च वरदं हस्तविभ्राणं मूषकध्वजं रक्तं लम्बोदरं क्षुल्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टादौ प्रकृतेः पुरुषात् परम् एवं ध्यायत्यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि यावत् त्वमामं वक्तारमं श्रोतारमं दातारमं धातारम् अवानुचानमवशिष्यमव पश्चात्तातव पुरस्ताताव उत्तराताताव दक्षिणाताताव चोर्ध्वाताताव अधरातात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयाः त्वम् आनन्दमयस्त्वं ब्रह्ममयाः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदं तत्तो तिष्ठति सर्वं जगदं त्वयि सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो निरो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वमावस्थात्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इंद्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वं गणादिं पुरमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः पर्तारः अर्धेन्दुरसितं तारेण वृद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् आकारो मध्यमरूपम् अनुस्वारः शान्तरूपं बिन्दुरुत्तररूपं नादः स्कन्दानं सहितासन्धिः तैषा गणेश विद्या गणकुरुषिः निचरुद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशवं कुशधारिणं रदं च वरदं हस्तविभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृतेः पुरुषात् परम् एवं ध्यायत्यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवनुचारम् अवशिष्टम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात् अव दक्षिणातात अव चोर्ध्वातात अवाधरातात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयाः त्वम् आनन्दमयस्त्वं ब्रह्ममयाः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तोऽस्तिष्ठति सर्वं जगदं त्वयि लयमेष्यति सर्वं जगदं त्वयि प्रत्ययति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वमावस्थात्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इंद्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वं गणादिं पुरमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः पर्तारः अर्धेन्दुरसितं तारेण वृद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपं बिन्दुरुत्तररूपं नादः स्कन्दानं सहितासन्धिः तैषा गणेश विद्या गणकुरुषिः निचरुद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशवं कुशधारिणं रदं च वरदं हस्ते विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृतेः पुरुषात् परम् एवं ध्यायत्यो नित्यं स योगी योगिनां वरः
नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते हस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसूताय श्री वरदमूर्तये नमो नमः. ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमासि त्वमेव केलं कर्तासि त्वमेव केलं धर्तासि त्वमेव केलं हर्तासि त्वमेव सर्वखरीदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं नृत्यमच्मि सत्यमच्मि अवत् ब्रह्मा अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवाणुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तातात् अवत्तरातात् अवदक्षिणातात् अवचोर्दातात् अवधरातात् सर्वतोमा पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दनिधेसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमय विज्ञानमयसि सर्वजनितं तत्त्वज्जायते सर्वजनितं तत्त्वश्चितति सर्वजनितं त्वयिमेष्यति सर्वजनितं त्वयि प्रत्येति त्वं मुमेरापो नरो निर्वहः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोदहन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इंद्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भुवः स्वरोमगणादि प्रमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुरसितं ताण्डवृद्धम् एतत्त्वनुसरूपं गकारोपरूपम् अकारो मध्यरूपम् अनुस्वर्चिन्त बिन्दुरूपं नादसन्धानं सहिता सन्धिः सहिषा गणेशविद्या गणक ऋषिः निश्चिद्रं गायत्री छंदा गणपतिर्देवता ओम गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशं कुशदाण्डमृतचोर्दम् अस्ति बिभ्राणं वृषध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुदिक्तं मम रक्तपुष्पे सुभूषितं भक्तानुकम्पिनं देवं जगत्कर्मोचितम् आविर्भूतं च सृष्टादुर्ते पुरुषात्रम् एवं ध्यानित्यं सुयोग योगिना वरः नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्तेस्तु लंबोदरकदन्ताय विघ्ननाशिने शिवसुताय श्री वरदमूर्ते नमो नमः श्री गणेशाय ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखरीदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं नृत्यमच्मि सत्यमच्मि अवत्वम्मा अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवाणुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तातात् अवत्तरातात् अवदक्षिणातात् अवचोर्दातात् अवधरातात् सर्वतोमा पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमय विज्ञानमयसि सर्वजनितं तत्त्वज्जायते सर्वजनितं तत्त्वश्चितति सर्वजनितं त्वयिमेष्यति सर्वजनितं त्वयि प्रत्येति त्वं मुमेरापो नरो निर्वहः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोदहन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इंद्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भुवः स्वरोमगणादि पुरमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुरसितं ताण्डवृद्धम् एतत्त्वनुसरूपं गकारोपरूपम् अकारो मध्यरूपम् अनुस्वारश्चित्त बिन्दुरूपं नादसन्धानं सहिता सन्धि सहिषा गणेशविद्या गणक ऋषिः निश्चिद्रं गायत्री छन्दः गणपतिर्देवता ओम गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशं कुशदाण्डमृतचोर्दं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तं मम रक्तपुष्पे सुभूषितं भक्तानुकम्पितं देवं जगत्कर्मोचितम् आविर्भूतं च सृष्टादुर्ते पुरुषात्रम् एवं ध्यानित्यं स योग योगिना वरः नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्तेस्तु लंबोदरकदन्ताय विघ्ननाशिने शिवसुताय श्री वरदमूर्ते नमो नमः ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखरीदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं नृत्यमच्मि सत्यमच्मि अवत्वम्मा अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवाणुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तातात् अवत्तरातात् अवदक्षिणातात् अवचोर्दातात् अवधरातात् सर्वतोमा पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयसि त्वं प्रत्यक्षं ज्ञानमय विज्ञानमयसि सर्वजनितं तत्त्वज्जायते सर्वजनितं तत्त्वश्चितति सर्वजनितं त्वयिमेष्यति सर्वजनितं त्वयि प्रत्येति त्वं मुमेरापो नरो निर्वहः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोदहन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इंद्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भुवः
गणादि पुरमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतरा अर्धेन्दुरसितं ताण्डवृतं एततो स्वरूपं गकारोपूर्वम् आकारो मध्यरूपम् अनुस्वरचिन्त बिन्दुरूपं नादसन्दनं सहिता सन्धि सैषा गणेश विद्या गणक ऋषी निचित्रम गायत्री छंदः गणपती ओम गणपती देवता ओम गणपती नमः एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशंकुशधारणप्रदं च वर्धमस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूल्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तं मम रक्तपुष्पे सुभूषितं भक्तानुकंपितं देवं जगत्प्रमुचितं आविर्भूतं च सृष्टात् प्रकृते पुरुषात्तरम् एवं ध्यान नित्यं स योग योगिनावरः नमो व्रातपते नमो गणपते नमः प्रमदपते नमस्ते स्तुलमन्द्रगन्ताय विघ्ननाशिने शिवसुताय श्री भरतमूर्ते नमो नमः ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वासि त्वमेकलं कर्तासि त्वमेकलं धर्तासि त्वमेकलं हर्तासि त्वमेव सर्वकलितं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं नृत्यमच मे सत्यमच मे अवत्वम्मा अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवाणुचारम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अव दक्षिणातात् अवचोरतात् अवधरातात् सर्वतोमा पायी पायी समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमनस्तं ब्रह्ममयः त्वं सच्च आवाज गेला. चत्वारि वाक्पदानि त्वं गुणत्रयातीतो त्वं देहत्रयातीतो त्वं कालत्रयातीतो त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भुवस्वरं गणादि पुरमुच्चार्य वर्णादि तदनन्तरम् अनुस्वाराः परतरा अर्धेन्दुरसितं ताण्डवृतं एतत्त्वं नृरूपं गकारो पूर्वरूपम् आकारो मध्यरूपम् अनुस्वरचिन्तो बिन्दुरूपं नादसन्धानं सहिता सन्धि सैषा गणेश विद्या गणक ऋषिः निचित्रं गायत्री छन्दः गणपतिर्देवता ओम गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशंकुशधारणप्रदं वर्धमस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूल्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तं मम रक्तपुष्पे सुभूषितं भक्तानुकंपितं देवं जगत्कर्मोचितम् आविर्भूतं च सृष्टात् प्रकृते पुरुषात्तरम् एवं ध्यान नित्यं यो स योग योगिनावरः नमो व्रातपते नमो गणपते नमः प्रमदपते नमस्ते स्तुलमन्द्रगन्ताय विघ्ननाशिने शिवसुताय श्री वरदमूर्ते नमो नमः ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वासि त्वमेकलं कर्तासि त्वमेकलं धर्तासि त्वमेकलं हर्तासि त्वमेव सर्वकृतं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं नृत्यमच मे सत्यमच मे अवत्वम्मा अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवाणुचारम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवत्तरातात् अवदक्षिणातात् अवचोरतात् अवधरातात् सर्वतोमा पायी पायी समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयसि त्वं प्रत्यक्षं ज्ञानमय विद्यान्मयसि सर्वजतितं तत्त्वज्जायते सर्वजतितं तत्त्वश्चितति सर्वजतितं त्वयि प्रत्येति सर्व त्वं भूमि रापो नरनिर्वाह त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं देहत्रयातीत त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भुवस्वरं गणादि पुरमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारा परतरा अर्धेन्दुरसितं ताण्डवृतं एतत्त्वं नृरूपं गकारो पूर्वरूपम् आकारो मध्यरूपम् अनुस्वरचिन्त बिन्दुरूपं नादसन्धानं सहिता सन्धि सैषा गणेश विद्या गणक ऋषिः निचित्रं गायत्री छन्दः गणपतिर्देवता ओम गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशंकुशधारणप्रदं च वर्धमस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूल्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तं मम रक्तपुष्पे सुभूषितं भक्तानुकंपितं देवं जगत्कर्मचितम् आविर्भूतं च सृष्टात् प्रकृते पुरुषात्तरम् एवं ध्यायति यो नित्यं सो योग योगिनवरः नमो व्रातपते नमो गणपते नमः प्रमदपते नमस्ते स्तुलमन्द्रगन्ताय विघ्ननाशिने शिवसुताय श्री वरदमूर्ते नमो नमः ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वासि त्वमेकलं कर्तासि त्वमेकलं धर्तासि त्वमेकलं हर्तासि त्वमेव सर्वकृतं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं नृत्यमच मे सत्यमच मे अवत्वमा अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुशिष्यम् अवानुचानमोशिष्यम् अवपश्चातात् अवपुरस्तात् अवत्तरातात् अवदक्षिणातात् अवचोरधातात् अवधरातात् सर्वतोमा पायी पायी समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयसि त्वं प्रत्यक्षं ज्ञानमय विद्यान्मयसि सर्वजतितं तत्त्वज्जायते सर्वजतितं तत्त्वश्चितति सर्वजतितं त्वयिदेवेष्यति सर्वजतितं त्वयि प्रत्येति त्वं भूमि रापो नरो निर्वाह त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधार
मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इंद्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चंद्रमास्तं ब्रह्म भूर्भुवः स्वरम गणादि प्रमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारं परतरः अर्धे दुरसितं तारणं रुद्रम् एतत्त्वं नुसरूपं गकारो पुरूपम् आकारो बुद्धिरूपम् अनुस्वरचिन्त बिन्दुरूपं नादसन्दनं सहिता संधि सैषा गणेश विद्या गणक ऋषि निचिद्रं गायत्री छन्दः गणपतिर्देवता ओम गण गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशं कुशधरणं रदन्त्यवर्धम् अस्ति बिभराणं मुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुदिक्तं रक्तपुष्पे सुपूजितं भक्तानुकम्पितं देवं जगत्कर्मोचितम् आविर्भूतं च सृष्टात् प्रकृते पुरुषात्तरम् एवं ध्याय नित्यं सो योगिनवरः नमो व्रातपते नमो गणपते नमः परमतपते नमस्ते स्तुलमद्रगन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वासि त्वमेकलं कर्तासि त्वमेकलं धर्तासि त्वमेकलं हर्तासि त्वमेव सर्वकलिदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं नृत्यमच्मे सत्यमच्मे अवत्ब्रह्मा अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचारम् अवशिष्यम् अवपश्चातात् अवपुरस्तातात् अवतुरातात् अवदक्षिणातात् अवचोर्धातात् अवधरातात् सर्वतोमा पायी पायी समन्तात् त्वं वाङ्मयस्तं चिन्मयः त्वमानन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमय विज्ञानमयसि सर्वजनितं तत्तज्जायते सर्वजनितं तत्तश्चितति सर्वजनितं त्वयलेमेष्यति सर्वजनितं त्वयि प्रत्येति त्वं मुमेरापो नरो निर्वहा त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इंद्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चंद्रमास्तं ब्रह्म गुरुगुरुसर्व गणादि पुरुमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धे दुलसितं तारणमृतम् एतत् स्वल्पं गकारोपरूपम् आकारो मध्यरूपम् अनुस्वारचिन्त बिन्दुरूपं नादसन्धानं सहिता संधि सहिषा गणेश विद्या गणक ऋषिः निचिद्रं गायत्री छन्दः गणपति देवता ओम गण गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशं कुशधरणं रदन्त्यवर्धम् अस्ति बिभराणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुदिक्तं रक्तपुष्पे सुपूजितं भक्तानुकम्पितं देवं जगत्कर्मोचितम् आविर्भूतं च सृष्टात् प्रकृते पुरुषात्तरम् एवं ध्याय नित्य यो नित्यं यो स योगी योगिनवरः नमो व्रातपते नमो गणपते नमः प्रमदपते नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव केवल सर्वखल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवक्तमाम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानम् अवशिष्टम् अवपश्चातात् अवपुरस्तात् अवोत्तरात् अवदक्षिणात् अवचोद्वारात् अवोद्धरात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मयस्तं चिन्मया त्वम् आनन्दमयस्य ब्रह्ममया तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्त्वशिष्टति सर्वं जगदिदं त्वलिमेष्टति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीता तं देहत्रयातीता तं कालत्रयातीता तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयातीतात्मका तं योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इंद्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चंद्रमास्तं ब्रह्म भूर्वस्वरोम गणादीन् पूर्वमुच्चार्यं वर्णादि तदनन्तरमनुस्वार परतनार्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तिरूपं बिन्दुरुत्तरूपं नादं संगानं संहिता सन्धि सैषा गणेश विद्या गणकृषि निचृत गायत्री छन्दा गणपतिर्देवता ओम गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुरस्तं पाशमङ्कुशधारिणं रदञ्च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवास रक्तगन्धानुलिप्तं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टायतो प्रकृते पुरुषात् परमेवं ध्यायन्ति नित्यं स योगी योगिनां वरः नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्तेस्तु लम्बोदरे एकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्ते नमो नमः ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दत्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवक्तमाम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्टम् अवपश्चातात् पुरस्तात् अवोत्तरात् अवदक्षिणात् अवचोद्वारात् अवोद्धरात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मयस्तं चिन्मया त्वम् आनन्दमयस्य ब्रह्ममया तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्त्वशिष्टति
सर्वं जगदिदं त्वलिमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीता तं देहत्रयातीता तं कालत्रयातीता तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयातीतात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भस्वरो मगणादिं पूर्वमुच्चार्यं वर्णादि तदनन्तरम् अनुस्वार परतरारदिन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारो पूर्वरूपम् आकारो मध्यम रूपम अनुस्वार शांति रूपम बिंदुरुत्तर रूपम नादम संदानम संहिता संधि शेषा गणक ऋषी निचृत गायत्री छंदा गणपती देवता ओम गंगणपते नमः एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमङ्कुशधारिणं ददं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवास रक्तगन्धानुलिप्तां रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टाय प्रकृते पुरुषात् परम् एवं ध्यायन्ति नित्यं स योगी योगिनाम्बरा नमो प्रातपते नमो गणपते नमो प्रमथपते नमस्तेऽस्तु लम्बोदरे एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः ओम भद्रं कर्णेभिः शृणुयामदेवि स्वयं ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दत्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि अवक्तमामवक्तारमवशोतारमवधातारमवधातारम् अवानुचानमवशिष्यमपश्यतातव पुरस्तातव दक्षिणातव चोद्वारताव उद्धरातात सर्वतो मां पाहि पाहि समान्तात् वाङ्मयास्तं चिन्मयातं आनन्दमयस्य ब्रह्ममया तं सच्चिदानन्दादित्यसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्त्वशिष्टति सर्वं जगदिदं त्वलिमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीता तं देहत्रयातीता तं कालत्रयातीता तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयातीतात्मकः त्वं योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भस्वरो मगणादिं पूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वार परतरारदिन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वार शान्तिरूपं बिन्दुरुत्तरूपं नादं संदानं संहिता संधि शेषा गणेश विद्या गणक ऋषि निचृत गायत्री छंदा गणपतिर्देवता ओं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमङ्कुशधारिणं ददं च वरदमस्ते बिभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवास रक्तगन्धानुलिप्तं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टाय प्रकृते पुरुषात् परमेवं ध्यायन्ति नित्यं स योगी योगिनाम्बरा नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्तेऽस्तु लम्बोदरे एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि अवक्तमामवक्तारमवश्रोतारमवधातारम् अवानुचानमवशिष्यमपश्चातातव पुरस्तातव उत्तरातातव दक्षिणातातव चोद्वारतातोद्धरातात सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मयास्तं चिन्मयातं आनन्दमयस्य ब्रह्ममयातं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्त्वशिष्टति सर्वं जगदिदं त्वलिमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीता तं देहत्रयातीता तं कालत्रयातीता तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयातीतात्मका तं योगिनो ध्यायन्ति नित्यं तं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भस्वरो मगणादिं पूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वार परतरारदिन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तिरूपं बिन्दुरुत्तरूपं नादं संदानं संहिता संधि शेषा गणेश विद्या गणक ऋषि निचृत गायत्री छंदा गणपतिर्देवता ओं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवास रक्तगन्धानुलिप्तां रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टाय प्रकृते पुरुषात् परम् एवं ध्यायन्ति नित्यं स योगी योगिनाम्बरा नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्तेऽस्तु लम्बोदरे एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव एक मिनिट ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं सर्वखल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि अवक्तमामवक्तारमवशोतारमवधातारमवानुचानमवशिष्यम् अवपश्चातातव पुरस्तातव उत्तरातातव दक्षिणातातव चोद्वारतातोद्धरातात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मयास्तं चिन्मयातम् आनन्दमयस्य ब्रह्ममयातं सच्चिदानन्दादित्यस्य तं प्रत्यक्षं ब्रह्मासि
तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वनिमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीता तं देहत्रयातीता तं कालत्रयातीता त्वं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयातीतात्मका तं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं गणादिपूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वार परतरा अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तिरूपं बिन्दुरुत्तरूपं नादं सन्दानं संहिता सन्धि सैषा गणेश विद्या गणकृषि नित्युत गायत्री छन्दः गणपतिर्देवता ॐ गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुरस्तं पाशमङ्कुशधारिणं मृगञ्च वरदमस्ते त्रिभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवास रक्तबन्धानुलिप्ताङ्ग रक्तपुष्पे सुभूषितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टायतो प्रकृते पुरुषात् परमेवं ध्यायन्त्यो नित्यं स योगी योगिनाम्बरा नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्तेऽस्तु लम्बोदरे एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः ओम नमस्ते गणपते त्वमेव एक मिनिट ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दत्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं श्रुतं वच्मि सत्यं वच्मि वक्तमामवक्तारमव श्रोतारमवधातारमवधातारमवानुचानमवशिष्यमव पश्चात् पुरस्तात् उत्तरार्थात् दक्षिणार्थात् वचोद्वारतात् उद्धरार्थात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्तं चिन्मया त्वमानन्दमयस्य ब्रह्ममया तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्त्वशिष्टति सर्वं जगदिदं त्वलीमेष्टति सर्वं जगदिदं त्वयि प्रत्ययति त्वं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीता तं देहत्रयातीता तं कालत्रयातीता त्वं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयातीतात्मका त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म पूर्वस्वरोमगणादीन् पूर्वमुच्चार्यं वर्णादीन् तदनन्तरम् अनुस्वार परतरार्धेन तुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तिरूपं बिन्दुरुत्तरूपं नादं सन्दानं संहिता सन्धि सैषा गणेश विद्या वनकृषि निचृत गायत्री छन्दः गणपतिर्देवता ॐ गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुरस्तं पाशमङ्कुशधारिणं मृदञ्च वरदमस्ते बिभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवास रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पे सुभूषितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टायतो प्रकृते पुरुषात् परमेवं ध्यायन्त्यो नित्यं स योगी योगिनाम्बरा नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्तेऽस्तु लम्बोदरे एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केलं कर्तासि झालं ना माझं सर्वं ब्रह्मासि त्वं साक्षादात्मासि नित्यं मृतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अव उत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयत्सं चिन्मया त्वम् आनन्दमयत्सं ब्रह्ममयः त्वं सच्चिदानन्दा द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरं गणादिं पूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारः शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्धि शेषा गणेश विद्या गणकृषिः निचृत गायत्री छन्दः गणपतिर्देवता ओम गणपतये नमः ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणीं मृदं च वरदमस्ति बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टतो प्रकृते पुरुषात् परं
एवं ध्यायते नित्यं स योगी योगिनां वरा नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं कृतं वच्मि सत्यं वच्मि अवत्वं मा भवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्वं चिन्मया त्वम् आनन्दमयस्वं ब्रह्ममयः त्वं सच्चिदानन्दा द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीता त्वं देहत्रयातीता त्वम् अवस्थात्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरं गणादीन् पूर्वमुच्चार्यं वर्णादीं तदनन्तरम् अनुस्वारः परतरा अर्धेन्दुरसितं तारिणरुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वार श्वान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धि शेषा गणेश विद्या गणकृषिः निचृत गायत्री छन्दः गणपतिर्देवता ओम गणपतये नमः। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कोशधारिणीं मृतं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुरिक्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायते नित्यं स योगी योगिनां वरा नमो व्रातपते नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः व्यशेमदेवहितं यदायुः। ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शान्तिः शान्तिः शान्तिः। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्वं चिन्मया त्वम् आनन्दमयस्वं ब्रह्ममयः त्वं सच्चिदानन्दा द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरं गणादीं पूर्वमुच्चार्यं वर्णादीं तदनन्तरम् अनुस्वारः परतरा अर्धेन्दुरसितं तारिणरुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वार श्वान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः शेषा गणेश विद्या गणकृषिः निचृत गायत्री छन्दः गणपतिर्देवता ओम गणपतये नमः। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणीं ऋतं च वर्धं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुरिक्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायते नित्यं स योगी योगिनां वरा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीर्षे योधिते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवस्कृतं पापं नाशयति रात्रधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधियानो अपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षं शिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलं वाप्नोति य साज्यसम्यग्भिर्यते स सर्वलभते स सर्वलभते अष्टो ब्राह्मणान् सम्यक् ग्राह्यत्वा सूर्ये वर्चसि भवति सूर्ये ग्रहे महानद्या प्रतिमा सन्निधो वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति
य एवं वेद इत्युपनिषत् ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गे स्तुष्टुवांसस्तनूभिः वैश्यमदेव हितं यदायुः ओम स्वस्ति न इंद्र वृद्धश्रवः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम सहनावतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधितमस्तु मां विद्विषामहे ओम शांती शांती शांती. जप कोण घेत आहे का? ओम गण गणपतये नमःचा जप घ्या. एकशे 8 वेळा म्हणायचे का ओम गण गणपती नमः? हो 108 वेळेस. हा घेऊ का मुली? हो चालेल. हा एकच मिनिट. ओम गं गणपते नमः. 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 कायेन वाचा मनसेंद्रियर्वा बुद्ध्यात्मना वा प्रकृती सवा करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि. परमपिता परमेश्वर आणि ज्या ज्या देवी देवतांना आपण आवाहन केले होते आणि श्री सिद्धिविनायक गणपती यांचे सगळ्यांचे अनंत धन्यवाद धन्यवाद धन्यवाद. आणि आपल्या प्रत्येकाचे ह्या पाठात सहभागी झाल्याबद्दल प्रत्येकाचे धन्यवाद धन्यवाद धन्यवाद. थँक्यू सो मच ऑल ऑफ यू. व्हिडिओज ऑन करा, फोटो काढून देते. असीम धन्यवाद माई. थँक्यू सो मच. व्हिडिओज ऑन करा म्हणजे मला फोटो काढते. अगं बाई हे शोना
असे असे थँक्यू सो मच. धन्यवाद सगळ्यांचे. बघते आता हे रेकॉर्डिंग जर झालं असेल तर यूट्यूबवर टाकते मी. बघूयात आज होतंय की नाही. केलं तर आहे, बघूयात आता. सर्वांचे धन्यवाद. थँक्यू सो मच. अरे हा सर्वांचे शैलाताई धन्यवाद. एकच मिनिट हा. शैलाताई तू आज एक जास्तीचा घेतलाय बरं का.